श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं विंशः सर्गः शार्दूलनान्नि यातुदाने सुग्रीव पालिता वानरसेना लंकां समभिवर्तत इत्यादि कथयति। सुग्रीवोपदेशार्थं रावणेन प्रहितः शुकाभिदो राक्षस उपदेष्टुं च प्रवृत्तः कपिभिर् जीवग्राहं गृहीत्वा भृशं निगृहीतोपि रामोपमोचितः सुग्रीवं रावणोक्तं कथयति इत्यादि। ततो निविष्टां ध्वजिनीं सुग्रीवेणाभिपालितां ददश राक्षसोभ्येत्य शार्दूलो नाम वीर्यवान् चारो राक्षसराजस्य रावणस्य दुरात्मनः तां दृष्ट्वा सर्वतोभ्यग्रां प्रतिगम्य स राक्षसः आविश्य लंकां वेगेन राजानमिदमब्रवीत् एष वै वानर रक्षोर्गो लंकां समभिवर्तते। आगतश्चाप्रमेयश्च द्वितीय इव सागरः पुत्रौ दशरथस्येमौ भ्रातरौ रामलक्ष्मणौ उत्तमौ रूपसंपन्नौ सीतायाः पदमागतौ एतौ सागरमासाद्य सन्निविष्टौ महाद्युते बलं चाकाशमावृत्य सर्वतो दशयोजनं तत्त्वभूतं महाराज क्षिप्रं वेदितुमर्हसि तव दूता महाराज क्षिप्रमर्हन्ति वेदितुम् उपप्रदानं सान्त्वं वा भेदो वात्र प्रयुज्यतां। शार्दूलस्य वच श्रुत्वा रावणो राक्षसेश्वरः उवाच सहसा व्यग्रः सम्प्रदार्यार्थमात्मनः शुकं साधु तदा रक्षो वाक्यमर्थविदं विदाम्बरं सुग्रीवं ब्रूहि गत्वा शूराजानं वचनान् मम यतां सन्देशमक्लीबम् अक्लीबं श्लक्ष्णया परया गिरा त्वं वै महाराज कुलप्रसूतो महाबलश्चक्षरज्जसुतश्च सकश्चनार्थस्तव नास्त्यन् अनर्थस्तथापि मे भ्रातु समो हरीश अहं यद्यहरं भार्या राजपुत्रस्य धीमतः किं तत्र तव सुग्रीव किष्किन्धां प्रति गम्यताम् हरिभिर्लंका प्राप्तुं शक्या कथञ्चन देवैरपि सगन्धैर्वैः किं पुनर्नरवानरैः स तदा राक्षसेन्द्रेण सन्दिष्टो रजनीचरः शुको विहङ्गमो भूत्वा तूर्णमाप्लुत्य चाम्बरं स गत्वा दूरमध्वानम् उपर्युपरि सागरं संस्थितो ह्यम्बरे वाक्यं सुग्रीवमिदमब्रवीत् सर्वमुक्तं यथादिष्टं रावणेन दुरात्मना तत्प्रापयन्तं वचनं तूर्णमाप्लुत्य वानराः प्रापद्यन्तत्तदा क्षिप्रं लोप्तुं हन्तुं च मुष्टिभिः सर्वैः प्लवङ्गैः प्रसभम् निगृहीतो निशाचरः गगनाद्भूतले चाशु प्रतिगृह्यावतारितः वानरैः पीड्यमानस्तु शुको वचनमब्रवीत् न दूतान् घ्नन्ति काकुत्स्थ वार्यन्तां साधु वानराः यस्तु हि त्वामयं भर्तुः स्वमयं सम्प्रधारयेत् अनुक्तवादीदूतः संसदूतो वधमर्हति। शुकस्य वचनं रामः श्रुत्वा तु परिदेवितम् उवाच मामधिष्ठेति धृतशाखा मृगाशिवान् स च पत्र लघुर्भूत्वा हरिभिर्दर्शितेऽपि
हर्षिते भये अंतरिक्षे स्थितो भूत्वा पुनर्वचनम अब्रवीत सुग्रीव सत्व संपन्न महाबल पराक्रम किं मया खलु वक्तव्यो रावणो लोक रावणः स एव मुक्तस् प्लवगाधिपस्तदा प्लवङ्गमानां ऋषभो महाबलः उवाच वाक्यं रजनीचरस्य च चारं शुकं शुद्धमदीन सत्वः न मेऽसि मित्रं न तथानुकम्प्यो न चोपकर्तासि न मे प्रियोऽसि अरिष्य रामस्य सहानुबन्धस् ततोऽसि बालीव वहाद्यमद्यः वद्यः निहन्यहं त्वां ससुतं सबन्धुं सज्ञातिवर्गं रजनीचरेश लङ्कां च सर्वां महता बलेन सर्वैः करिष्यामि समेत्य भस्म न मोक्ष्यसे रावण राघवस्य सर्वैः सहेन्द्रैरपि मूढसुप्तः गुप्तः अन्तर्हितः सूर्यपथं गतोऽपि तथैव पातालमनुप्रविष्टः गिरीशपादाम्बुजसङ्गतो वा हतोऽसि रामेण महानुजस्त्वम् तस्य ते त्रिषु लोकेषु न पिशाचं न राक्षसं त्रातारं नानुपश्यामि न गन्धर्वं न चासुरम् अवधित्वं जरावृत्तं रघुरुद्रराजं जटायुषं किं नु ते रामस्यान्निध्ये सकाशे लक्ष्मणस्य च हृता सीता विशालाक्षी यां त्वं गृह्य न बुध्यसे महाबलं महात्मानं दुरादर्शं सुरैरपि न बुध्यसे रघुश्रेष्ठं यस्ते प्राणान् हरिष्यति ततो ब्रवीत् बाली सुतो अप्यगन्धो अप्यङ्गदो हरिसत्तमः नायं दूतो महाप्राज्ञचारक प्रतिभाति मे तुलितं हि बलं सर्वम् अनेन तव तिष्ठता गृह्यतामागमल्लङ्कां मेतद्धि मम रोचते ततो राज्ञा समादिष्टा समुत्पत्य वलीमुखाः जगृहुश्च बबन्धुश्च विलपन्तम् अनाथवत् कस्तु वानरैश्चण्डैस्तत्र तैः सम्प्रपीडितः व्याचुक्रोश महात्मानं रामं दशरथात्मजं लुप्येते मे बलात् पक्षौ विद्येते मे तताक्षिणी यां च रात्रिं मरिष्यामि जाये रात्रिं च यायगं यामहं यां च रात्रिं मरिष्यामि जाये रात्रिं च यामहम् एतस्मिन्नन्तरे काले यन्मया ह्यशुभं कृतं सर्वं तदुपपद्येत जह्यं छेद्यति जीवितं नाघातयत्तता तदा रामः श्रुत्वा तत्परिदेवितं वानराणाब्रवीतामो ब्रवीत् रामो मुच्यतां दूत आगतः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे विंशः सर्गः।